नमः कृष्णाय नीलाय शिखिखण्डनिभाय च नमो नीलमधूकाय नीलोत्पलनिभाय च नमो निर्मांसदेहाय दीर्घश्रुतिजटाय च नमो विशालनेत्राय शुष्कोदरभयानका नमः पौरुषगात्राय स्थूलरोमाय ते नमः नमो नित्यं क्षुदार्ताय नित्यतृप्ताय ते नमः नमो घोराय रौद्राय भीषणाय कराणिने नमो दीर्घाय शुष्काय कालदंश्र नमोऽस्तु ते नमस्ते घोररूपाय दुर्निरीक्षाय ते नमः नमस्ते सर्वभक्षाय वलीमुखनमोऽस्तु ते सूर्यपुत्र नमस्तेऽस्तु भयदाहिने अधो दृष्टे नमस्तेऽस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यम् निष्प्रभाय नमो नमः तपसा ज्ञानदेहाय नित्ययोगरताय च ज्ञानचक्षुर्नमस्तेऽस्तु कास्यपाक्म सूनवे तुष्टो ददासि राज्यत्वम् क्रुद्धो हरसि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वयावलोकिताः सौरे दैन्यमासु व्रजन्ति ते ब्रह्मचक्रो यमश्चैव मुनयः सप्त तारकाः राज्यभ्रष्टा पतन्तीह तव दृष्ट्यावलोकितः त्वयावलोकितास्तेऽपि नाशम् यान्ति समूलतः प्रसादम् कुरु मे शौरे प्रणत्वाहित्वमर्थितः इति श्रीदशरथकृतशनिस्तोत्रम्